पिपासाया बुभुक्षाया वनं गच्छति पिपासाया बुभुक्षाया वनं गच्छति पिपासाया बुभुक्षाया वनं गच्छति पिपासाया बुभुक्षाया वनं गच्छति सः वनं गच्छति किं च करोति सः किं च करोति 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 वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति स्वेदः जायते तृषा जायते एकः शृङ्गालः वनं गच्छति सः वनं गच्छति इतः गच्छति किमपि न लभते ततः गच्छति किमपि न लभते श्रान्तः जायते खिन्न भवति एकः शृङ्गालः वनं गच्छति किं च पश्यति सः किं च पश्यति किं च पश्यति सः किं च पश्यति पश्यति द्राक्षालता सः पश्यति द्राक्षाफलम् सः पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृश्यते च तत्फलम् अनुक्षणे तन्मुखे रसः जायते अनुक्षणे तन्मुखे रसः जायते किं च करोति सः किं च करोति किं च करोति सः किं च करोति एकवारम् उत्पतति द्विवारम् उत्पतति त्रिवारम् उत्पतति पुनः पुनः उत्पतति स्वेदः जायते श्रम जायते लभतेन द्राक्षाफलम् किं च कथयति सः किं च कथयति किं च कथयति सः किं च कथयति आम्लं द्राक्षाफलम् इत्येव कथयति पलायते इत्येव कथयति पलायते